పరమేశ్వర భక్తి ఛానల్ వీక్షిస్తున్నటువంటి అశేష భక్తజన కోటికి రుద్రాభిషేక కార్యక్రమమునకు శుభస్వాగతం. కార్తీక మాసమున 30వ రోజు చిట్ట చివరి రోజుకి మనం చేరుకున్నాం. పరమేశ్వరుని ఆరాధించి అనేక మంది భక్తులు తమ తమ ఇష్టార్థములు పొంది ఇహపర సుఖములు పొందినట్టుగా అనేక కథల ద్వారా మనం తెలుసుకున్నాం. దక్షిణ దేశంలో జంబుకేశ్వర ప్రాంతంలో ఒకానొక రాజకుటుంబంలో లోహితాక్షుడు అనేటువంటి ఒకానొక రాజపుత్రుడు తాను దినదిన ప్రవర్ధమానమై శివభక్తిని పొందినటువంటి వాడై స్వామి సేవనే తన పరమావధిగా పెట్టుకొని రాజ్యాభిషిక్తుడైన పిమ్మట స్వామి సేవనే పరమ లక్ష్యంగా పెట్టుకొని ప్రతినిత్యం స్వామి సేవ చేస్తూ ఉండేటువంటి వాడు. తనకు ఒక ఆలయం కట్టాలనేటువంటి సంకల్పం కలిగింది. తన ధన సంపత్తులన్నింటినీ కూడా అక్కడ వెచ్చించి అద్భుతమైనటువంటి ఆలయాన్ని నిర్మించాలని సంకల్పించుకున్నాడు. చక్కగా ఆలయాన్ని నిర్మిస్తూ ఉన్నాడు. తన ధన సంపత్తులన్నీ కూడా శిల్పులకి, అక్కడ ఉండేటువంటి అందరికీ కూడా సమకూరుస్తూ ఉన్నాడు. చిట్ట చివరికి ఆయన తన ధనాగారం అంతా కూడా నిండుకున్నది. అయినను భక్తితో స్వామి మీద శ్రద్ధాశక్తులతో శిల్పులని వేడుకున్నాడు, యథాశక్తిగా నిర్మాణం గావించమని. తన భక్తికి మెచ్చినటువంటి వాడై పరమేశ్వరుడే ఒక వృద్ధుడి రూపంలో వచ్చి ప్రతినిత్యం ఆ శిల్పుల చేతిలో శ్రీ భస్మాన్ని ప్రసాదిస్తూ ఉండేటువంటి వాడు. ఆ భస్మాన్ని వాళ్ళు పోగు చేసుకుంటూ ఉండేవాళ్ళు. వాళ్ళందరికీ చెప్పారు, మీకు శుభం జరుగుతుంది, మీరు నిర్మాణాన్ని కొనసాగించండి అని చెప్పి. వారు ఏమాత్రం తొణకిసలాడకుండా చక్కగా శ్రద్ధాశక్తులతో శిల్పులందరూ కూడా భక్తి శ్రద్ధలతో ఆ వృద్ధుడిచ్చినటువంటి భస్మాన్ని స్వీకరించి దాన్ని ఒక పాత్రలో ఉంచి ప్రతినిత్యం కూడా వారు వారి వారి పనులు నిర్వర్తిస్తూ ఆ ప్రాకారాలతో కూడుకున్నటువంటి శోభాయమానమైనటువంటి దేవాలయాన్ని నిర్మింపజేశారు. చిట్ట చివరిగా చూస్తే ఆ భస్మమంతా కూడా బంగారమయ్యింది. వారికి ఆ శ్రమకు తగిన ఫలితం దక్కింది. అనంతరం ఆలయం నిర్మాణం పూర్తి అయింది. ఆ రాజుగారు అందు స్వామిని ప్రతిష్ఠింపజేసి ఆ జంబుకేశ్వరుని యొక్క అనుగ్రహం వలన తాను కూడా మోక్షాన్ని పొందినట్టుగా ఈ కథలో ఉన్నది. ఇలా ఒక్కరా ఇద్దరా 63 మంది నయనార్లు ఒక్కొక్కరు ఒక్కొక్క రకంగా, ఒకరు వస్త్రం నేసేవారు తమ చేత్తో వస్త్రాన్ని నేసి భక్తులకి స్వామికి సమర్పించి మోక్షాన్ని పొందినట్టుగా, గాత్రం అనగా సంగీతం వచ్చినటువంటి వారు యథాశక్తిగా స్వామికి సేవను వినిపించి వారు మోక్షాన్ని పొందినట్టుగా, అనేక విధాలుగా పుష్పాలు సమకూర్చి కొందరు, అలాగే భస్మ జలాలని పూజా వస్తువులను సమకూర్చి కొంతమంది, మానసికంగానే ఆరాధించి కొంతమంది, ఈ విధంగా అనేక రకాలుగా స్వామి పాదపద్మముల యందు తమ భక్తిని చాటుకొని ఆ స్వామి అనుగ్రహాన్ని పొందినట్టుగా ఈ 63 మంది నయనార్ల కథలలో మనం తెలుసుకున్నాం. ఈ కథలు విన్నా, స్వామిని పూజించినా స్వామి అనుగ్రహం తప్పనిసరిగా కలుగుతుంది అని ఈ పురాణంలో ఉన్నది. మరి అటువంటి పరమేశ్వరుని మనం ఈ రోజున స్వామిని ఆరాధిస్తూ స్వామి అనుగ్రహానికి మనం పాత్రులమవుదాం. అభిషేక కార్యక్రమాన్ని ప్రారంభించుకుందాం. ఓం ఆగమార్థం తు దేవానాం గమనార్థం తు రక్షసాం కురు ఘంటారవం తత్ర దేవతాహ్వానలాంఛనం. శ్రీ గురుభ్యో నమః. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనః శృण्वन्नोतिभिः सीदसादనం. श्रीमहागणाधिपतये नमः. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु. श्रीमहासरस्वत्यै नमः. ఆచమ్య ఓం కేశవాయ స్వాహ, ఓం నారాయణాయ స్వాహ, ఓం మాధవాయ స్వాహ, ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః, ఓం మధుసూదనాయ నమః, ఓం త్రివిక్రమాయ నమః, ఓం వామనాయ నమః, ఓం శ్రీధరాయ నమః, ఓం హృషీకేశాయ నమః, ఓం పద్మనాభాయ నమః, ఓం దామోదరాయ నమః, ఓం సంకర్షణాయ నమః, ఓం వాసుదేవాయ నమః, ఓం ప్రద్యుమ్నాయ నమః, ఓం అనిరుద్ధాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం అధోక్షజాయ నమః, ఓం నారసింహాయ నమః, ఓం అచ్యుతాయ నమః, ఓం జనార్దనాయ నమః, ఓం ఉపేంద్రాయ నమః, ఓం హరయే నమః, ఓం శ్రీకృష్ణాయ నమః, ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. उत्तिष्ठन्तो भूतपिशाचाः ये ते भूमिभारकाः ये तेषामविरोधेन ब्रह्मकर्म समारभे। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरो मम उपात्तदुर्दक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं शुभाभ्यां शुभे अभ्युदयमुहूर्ते श्रीमहाशम्भोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यदेशे तिरुमलतिरुपतिदेवस्थानसञ्चालित श्रीवेङ्कटेश्वरवेदविश्वविद्यालयप्राङ्गणान्तर्गतध्यानारामे श्री उमाबृहदीश्वरस्वामिसन्निधौ समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीविश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे कृष्णपक्षे अमाजान्तिथौ बृहस्पतिवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभतिथौ శ్రీ పరమేశ్వరముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం సంకల్పాన్ని పఠిద్దాం. శ్రీ ఉమా బృహదీశ్వర దేవతానుగ్రహేణ శ్రీ ఉమా బృహదీశ్వర దేవతానుగ్రహేణ సర్వేషాం సర్వేషాం భక్తజనానాం భక్తజనానాం సకలాపన్నివృత్తిపూర్వకం సకలాపన్నివృత్తిపూర్వకం సమస్తరోగోపశాంత్యర్థం సమస్తరోగోపశాంత్యర్థం చింతిత మనోరథ సిద్ధ్యర్థం చింతిత మనోరథ సిద్ధ్యర్థం క్షేమస్థైర్య క్షేమస్థైర్య ధైర్య వీర్య ధైర్య వీర్య విజయాభయ విజయాభయ ఆయురారోగ్య ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామమోక్ష కామమోక్ష పురుషార్థ సిద్ధ్యర్థం పురుషార్థ సిద్ధ్యర్థం తిరుమల తిరుపతి దేవస్థాన ద్వారా తిరుమల తిరుపతి దేవస్థాన ద్వారా సంకల్పితాయాం సంకల్పితాయాం కార్తీక మాస కార్తీక మాస అభిషేక దీక్షాచర్యాయాం అభిషేక దీక్షాచర్యాయాం త్రింశత్తమ దివసే త్రింశత్తమ దివసే శ్రీ ఉమా బృహదీశ్వర దేవతాముద్దిశ్య శ్రీ ఉమా బృహదీశ్వర దేవతాముద్దిశ్య శ్రీ ఉమా బృహదీశ్వర దేవతా ప్రీత్యర్థం శ్రీ ఉమా బృహదీశ్వర దేవతా ప్రీత్యర్థం ఆచార్య ముఖేన ఆచార్య ముఖేన ఉపన్యాసపూర్వక లఘున్యాసపూర్వక రుద్రాభిషేకం కరిష్యామహే రుద్రాభిషేకం కరిష్యామహే. రుద్రస్నానాభిషేక విధిం ఆఖ్యాస్యామః. ఆత్మని దేవతా స్థాపయేతు. ప్రజననే బ్రహ్మా తిష్టతు, పాదయోర్విష్ణుస్తిష్టతు, హస్తయోర్హరస్తిష్టతు, బాహ్వోరింద్రస్తిష్టతు, జఠరే అగ్నిస్తిష్టతు, హృదయే శివస్తిష్టతు, కంఠే వసవస్తిష్టంతు, వక్త్రే సరస్వతీ తిష్టతు, నాసికయోర్వాజుస్తిష్టతు, నయనయోశ్చంద్రాదిత్యో తిష్ఠేతాం, కర్ణయోరశ్వినో తిష్ఠేతాం, లలాటే రుద్రాస్తిష్టంతు, మూర్ధ్న్యాదిత్యాస్తిష్టంతు, శిరసి మహాదేవస్తిష్టతు, శిఖాయాం వామదేవస్తిష్టతు, పృష్ఠే పినాకీ తిష్టతు, పురతः శూలీ తిష్టతు, పార్శ్వయోः శివాశంకరौ తిష్ఠేతాం, సర్వతో వాయుస్తిష్టతు, తతో బహిः సర్వతోऽగ్నిర్జ్వాలామాలా పరివృతస్తిష్టతు, సర్వేష్వంగేషు సర్వా దేవతాः యథాస్థానం తిష్టంతు, మాం రక్షంతు. అగ్నిర్మే వాచి శ్రుతయతి యథా లింగమంగాని సంవృష్య. ఓం అగ్నిర్మే వాచశ్రుతః వాక్హృదయే హృదయం మయి అహమమృతే అమృతం బ్రహ్మణి వాయుర్మే ప్రాణే శ్రుతః ప్రాణో హృదయే హృదయం మయి అహమమృతే అమృతం బ్రహ్మణి సూర్యో మే చక్షుషి శ్రుతః చక్షుర్హృదయే హృదయం మయి అహమమృతే అమృతం బ్రహ్మణి చంద్రమా మే మనసి శ్రుతః మనో హృదయే హృదయం మయి అహమమృతే అమృతం బ్రహ్మణి దిశో మే శ్రోత్రే శ్రుతాః శ్రోత్రగో హృదయే హృదయం మయి అహమమృతే. अमृतम् ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरको हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि इन्द्रो मे बले श्रितः बलको हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ईशानो मे मन्यो श्रितः मन्युर्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः। कलशाराधनं करिष्ये। कलशस्य मुखे रुद्रः कण्ठे विष्णुः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा अर्ग्वेदोऽधैजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः। ॐ आकलशेषु धावति पवित्रे परिशिच्यते उक्थैर्यज्ञेषु वर्धते आपो वा इदं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपो नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागुस्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवरापो। गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु। श्री उमा बृहदीश्वर पूजार्थं कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य ॐ सद्यो जातं प्रपद्यामि आसनं समर्पयामि। सद्यो जाताय वै नमो नमः। पादयोः पाद्यं समर्पयामि। भवे भवे नातिभवे भवस्व मां। हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः। आचमनीयं समर्पयामि। वामदेवाय नमः। स्नानम् आदौ पञ्चामृतस्नानम्। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे। क्षीरेण स्नपयामि। ॐ दधिक्रावुन्नो अकारिषन्धिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुंषितारिषत्। स्नपयामि। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः। आज्येन स्नपयामि। ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्तोषधीः मधुनक्तमुदोषसि मधुमत्पार्थिवगौरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुना स्नपयामि। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमान् पदाभ्यः। शर्करया स्नपयामि। ॐ या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चन्त्वगुंहसः। मोदकेन स्नपयामि। ॐ आवोहिष्ठ। इत्थामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामगो यस्य क्षयाय जिन्वथा आपो जनयथा जनः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निकृतचरमाजामिष्टकाजागुं शतरुद्रीजे जपाभिषेके विनियोगः। सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टुभः तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ परमेश्वर ऋषिः श्री उमा बृहदीश्वर प्रसाद सिद्ध्यर्थे रुद्राभिषेके विनियोगः। ॐ नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः। मयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः। मयस्कराय च निरूढपशबन्धात्मने अनामिकाभ्यां नमः। नमः शिवाय च ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हुं। नमः शिवाय च ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने अस्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् आपातालनभस्थलान्तभुवनब्रह्माण्डमा विस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतलोकमीशमनिशं रुद्रानुवाकानुजपन् ध्यायेदीप्सितसिद्धये धृतिपदं विप्रोऽभिषिञ्चेच्छिवम्। ब्रह्माण्डव्याप्तदेहा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रक्षारुद्राक्षभूषा प्रणतभजहराः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यम्। ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मरदञ्च मे मृतञ्च मे लक्ष्मञ्च मे रामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातवदया नो रुद्रमृदया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागो रुद्राभितो दिक्षुश्रिताः सहस्रशो वैशागो हेळीमहे असंयोपसर्पति नीलग्रीवो विलोहितः उदैनम् गोपादृशन्नदृशन्नुदहार्यः उदैनम् विश्वा भूतानि सदृष्टो मृडयातिनः नमो। अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्तियोज्या याश्च देहस्तैषवः पराता भगवो वपा। अवदत्यधनुस्त्वगो सहस्राक्षशते शुधे। निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव। विज्यन्धनः कपर्दिनो विशल्यो मानवागोत। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतर्मेढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधिस्तवारे अस्मन्निधेहितम्। नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राय तथाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिने सेनानाम् पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सुराविभ्यो जिघागुंसद्भ्यो मुष्णदाम् पतये नमो नमो सिमद्भ्यो नक्तञ्जलभ्यः प्रकृन्तानाम् पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहदेभ्यश्च वो नमो नमो वृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च। नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेष्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हस्ते दानीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कौल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगोशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्काय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णहृद्याय च नमोपकुरमाणाय चाभिघ्नते च नमः आखिलते च प्रखिलते च नमो वक्किलिकेभ्यो देवानागो हृदयेभ्यो नमो विक्षेणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्धसस्पते दरिद्रं नीललोहिता एषां पुरुषाणामेषां पशूनां मा भेर्मारो मोहेषां किञ्चनाम मधु या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृणजीवसे इमा गो रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमनुरायते पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानोवधेः पितरं मोदमातरं प्रियामानस्तनुवो रुद्रलीलिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु लीलिषः वीरान्मानो रुद्रभामितोऽवधीर्हविष्मन्तो नमसा विधेमते आरात्ये गोघ्न उत पौरुषघ्ने क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षा च नो अधितदेव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः स्तुहिश्वरङ्गर्धसदं मृगन्न भीममुपहत्रुमुग्रम् मृडाय रित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडया मीढष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय वृत्तिं वसान आचरविनाकं बिभ्रदागहि विगिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगोहेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधाबाहुवोस्तव। हेतयः। तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागो सहस्रयोजने वधन्वानि तन्वसि। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रितिकण्ठाः शर्वाधः क्षमाचराः। नीलग्रीवाश्रितिकण्ठा दिवगो रुद्रा उपश्रिताः। ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः। ये भूतानामधिपतयो विशिखासः कपर्दिनः। ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान्। ये पथां पथिरक्षय ऐलवृदायव्यधः। ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिनः। य एतावन्तश्च भूयागुंसश्च निशो रुद्रामितस्थिरे। तेषागुं सहस्रयोजने वधन्वानि तन्वसि। नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृळयन्तु ते यन्ति यश्च नो द्वेष्टितं भोजम्भे दधामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ शान्ति शान्ति शान्तिः। अग्ना विष्णो सजोषसे मा वर्धन्तु वाङ्गिरः। द्युम्नैर्वाजेभिरागतम्। वादश्च मे प्रसवश्च मे प्रयतिश्च मे प्रतिदिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे वश्च मेऽम्भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे गुप्तं च मे गुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मरदं च मे मृगं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सख्यश्च मे समीरिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मेऽन्नं च मे क्षुच्च मे व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रिपुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णवत्स्यं च मे कृष्णवत्स्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे। अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगोंसुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागोंसुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च म आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुद्ग्राश्च मे निग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे वाग्देवतश्च मे आर्योजनश्च मे विघ्नश्च मे बलिहिश्च मे वेदिश्च मे धिष्णियाश्च मे सुरश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे धिषवने च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधमनीयश्च म आग्नेयध्वं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पजदाश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरी रङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रसन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पष्ठवाच्च मे पष्ठोही च म उक्षा च मे वशा च मर्षभश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पतां यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम्। एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चाभिजश्च क्रतुश्च सुवश्च मूर्धाजव्यष्टियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मणर्यज्ञनेर्बृहस्पतिरुक्थामदानि विश्वे देवाः सूक्तवाचः पृथिवीमातर्मामाभिगुंसेर् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासकोशश्रोजेन्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः हिरण्येनातिरोहति एतावानस्य महिमा अतो ज्यायागुष्ठपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्थौ दयित्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनादशने अभि तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीराज्यम् ग्रीष्म। शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अवध्यन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् पृषदाज्यम् पशोस्ताविश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः अर्थसामान्यज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मात् जायत तस्मादश्वा अजायन्त एके च भयादतः गावो ह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदधुः कतिधाव्यकल्पयन् मुखं किमस्य कौ बाहू कावोरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेकम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदनुयदास्ये धाता पुरस्ताद्यमुदा जहार शक्रः प्रहित्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृतः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतः पृथिव्येन साच्च विश्वकर्मणः समवर्तताहि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः पुरस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आदपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मम् जनयन्तः एवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सर्वशे ह्रीश्च लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्त्वद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 जातवेदसे सर्वामसोमरादि यतो निदहाति वेदः सनः परशरति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानद्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूज्य पृथ्वी बहुलाय उर्वी भवातोकाय तनयाय शय्योः विश्वानिनो दुर्गः जातवेदः सिन्धुर्ननावादुरिजातिपर्षि अग्ने अत्रिमन्मनसा गृणानोऽस्माकं बोध्यपिता तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुंहुमेव परमात्सहस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेद्यो अध्वरेषु सनाच्च होतानध्यक्षसत्सि स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इहमादयन्ता कात्यायनाय विद्महे कन्याकुमारि धीमहि। तन्नो दुर्गः प्रचोदयात्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము అతి పవిత్రము అఖల మిత్రము ఆనంద ప్రతిభాసము హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము అతి పవిత్రము అఖల విత్రము ఆనంద ప్రతిభాసము హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము. ఉపవాసములను చేసితే కొనగూడు సౌభాగ్యము ఉపవాసములను చేసితే కొనగూడు సౌభాగ్యము వ్రతములను పునరించితే సతతము కలుగును సత్ఫలితము హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము అతి పవిత్రము అఖల మిత్రము ఆనంద ప్రతిభాసము. స్నానాలు ఆచరించితే పుణ్యాలు కలుగును దీపాలను వెలిగించితే ఆపదలు తొలగును అపార మహిమల వెంకటేశ్వరుడు కృపా చంద్రికలు కురియును అపార మహిమల వెంకటేశ్వరుడు కృపా చంద్రికలు కురియును హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము అతి పవిత్రము అకల విత్రము ఆనంద ప్రతిభాసము హరిహరులకు ప్రీతి పాత్రము శ్రీకర కార్తీక మాసము. స్నానం సమర్పయామి. స్నానానంతరం ఆచమనీయం సమర్పయామి. జ్యేష్ఠాయ నమః. వస్త్రం సమర్పయామి. శ్రేష్ఠాయ నమః. ఉపవీతం సమర్పయామి. రుద్రాయ నమః. ఆభరణాని సమర్పయామి. కాలాయ నమః. గంధం సమర్పయామి. కలవికరణాయ నమః. అక్షతాన్ సమర్పయామి. బలవికరణాయ నమః. బిల్వదళం సమర్పయామి. ॐ भवाय देवाय नमः। शर्वाय देवाय नमः। ईशानाय देवाय नमः। पशुपतये देवाय नमः। रुद्राय देवाय। नमः। महते देवाय नमः। भवस्य देवस्य पत्न्यै नमः। शर्वस्य देवस्य पत्न्यै नमः। ईशानस्य देवस्य पत्न्यै नमः। पशुपतेर्देवस्य पत्न्यै नमः। रुद्रस्य देवस्य पत्न्यै नमः। उग्रस्य देवस्य पत्न्यै नमः। भीमस्य देवस्य पत्न्यै नमः। महतो देवस्य पत्न्यै नमः। निधनवदये नमः। निधनवदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ఓం శివాయ నమః। ఓం మహేశ్వరాయ నమః। ఓం శంభవే నమః। ఓం పినాకినే నమః। ఓం శశిశేఖరాయ నమః। ఓం వామదేవాయ నమః। ఓం విరూపాక్షాయ నమః। ఓం కపర్దినే నమః। ఓం నీలలోహితాయ నమః। ఓం శంకరాయ నమః। ఓం శూలపాణయే నమః। ఓం ఖట్వాంగినే నమః। ఓం విష్ణువల్లభాయ నమః। ఓం శిపివిష్టాయ నమః। ఓం అంబికానాథాయ నమః। ఓం శ్రీకంఠాయ నమః। ఓం భక్తవత్సలాయ నమః। ఓం భవాయ నమః। ఓం శర్వాయ నమః। ఓం త్రిలోకేశాయ నమః। ఓం శితికంఠాయ నమః। ఓం శివాప్రియాయ నమః। ఓం ఉగ్రాయ నమః। ఓం కపాలినే నమః। ఓం కామారయే నమః। ఓం అంధకాసురసూదనాయ నమః। ఓం గంగాధరాయ నమః। ఓం లలాటాక్షాయ నమః। ఓం కాలకాలాయ నమః। ఓం కృపానిధయే నమః। ఓం భీమాయ నమః। ఓం పరశుహస్తాయ నమః। ఓం మృగపాణయే నమః। ఓం జటాధరాయ నమః। ఓం కైలాసవాసినే నమః। ఓం కవచినే నమః। ఓం కఠోరాయ నమః। ఓం త్రిపురాంతకాయ నమః। ఓం వృషాంకాయ నమః। ఓం వృషభారూఢాయ నమః। ఓం భస్మోద్ధూళిత విగ్రహాయ నమః। ఓం సామప్రియాయ నమః। ఓం స్వరమయాయ నమః। ఓం త్రయీమూర్తయే నమః। ఓం అనీశ్వరాయ నమః। ఓం సర్వజ్ఞాయ నమః। ఓం పరమాత్మనే నమః। ఓం సోమసూర్యాగ్నిలోచనాయ నమః। ఓం హవిషే నమః। ఓం యజ్ఞమయాయ నమః। ఓం సోమాయ నమః। ఓం పంచవక్త్రాయ నమః। ఓం సదాశివాయ నమః। ఓం విశ్వేశ్వరాయ నమః। ఓం వీరభద్రాయ నమః। ఓం గణనాథాయ నమః। ఓం ప్రజాపతయే నమః। ఓం హిరణ్యరేతసే నమః। ఓం దుర్ధర్షాయ నమః। ఓం గిరీశాయ నమః। ఓం గిరిశాయ నమః। ఓం అనఘాయ నమః। ఓం భుజంగభూషణాయ నమః। ఓం భర్గాయ నమః। ఓం గిరిధన్వనే నమః। ఓం గిరిప్రియాయ నమః। ఓం కృత్తివాససే నమః। ఓం పురారాతయే నమః। ఓం భగవతే నమః। ఓం ప్రమథాధిపాయ నమః। ఓం మృత్యుంజయాయ నమః। ఓం సూక్ష్మతనవే నమః। ఓం జగద్వ్యాపినే నమః। ఓం జగద్గురవే నమః। ఓం వ్యోమకేశాయ నమః। ఓం మహాసేనజనకాయ నమః। ఓం చారు విక్రమాయ నమః। ఓం రుద్రాయ నమః। ఓం భూతపతయే నమః. ఓం స్థాణవే నమః. ఓం అహిర్బుద్ధిజాయ నమః. ఓం దిగంబరాయ నమః. ఓం అష్టమూర్తయే నమః. ఓం అనేకాత్మనే నమః. ఓం సాత్వికాయ నమః. ఓం శుద్ధ విగ్రహాయ నమః. ఓం శాశ్వతాయ నమః. ఓం ఖండపరశవే నమః. ఓం అజాయ నమః. ఓం పాశ విమోచకాయ నమః. ఓం మృడాయ నమః. ఓం పశుపతయే నమః. ఓం దేవాయ నమః. ఓం మహాదేవాయ నమః. ఓం అవ్యయాయ నమః. ఓం హరయే నమః. ఓం పూషదంతభిదే నమః. ఓం అవ్యగ్రాయ నమః. ఓం దక్షాధ్వరహరాయ నమః. ఓం హరాయ నమః. ఓం భగనేత్రభిదే నమః. ఓం అవ్యక్తాయ నమః. ఓం సహస్రాక్షాయ నమః. ఓం సహస్రపదే నమః. ఓం అపవర్గప్రదాయ నమః. ఓం అనంతాయ నమః. ఓం తారకాయ నమః. ఓం పరమేశ్వరాయ నమః. శ్రీ ఉమామహేశ్వర స్వామినే నమః. ఫలపత్రపుష్పూజా సమర్పయామి. బలాయ నమః. ధూపమాగ్రాపయామి. బలప్రమథనాయ నమః. దీపం దర్శయామి. ధూపదీపానంతరం ఆచమనీయం సమర్పయామి. సర్వభూతదమనాయ నమః. నైవేద్యం పరికల్పయామి. అమృతాపిధానమసి. ఉత్తరాపోషణం సమర్పయామి. హస్తౌ ప్రక్షాళయామి. పాదౌ ప్రక్షాళయామి. పునరాచమనీయం సమర్పయామి. మనోన్మనాయ నమః. తాంబూలం సమర్పయామి. తాంబూలచర్వణానంతరం ఆచమనీయం సమర్పయామి. అథ నీరాజనం. ఘోరేభ్యో ఘోర ఘోరతరేభ్యः సర్వేభ్యः సర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. सम्राजम् च विराजम् चाभिश्रीर्या च नो गृहे लक्ष्मीराष्ट्रस्य या मुखे च यामासमुसृतामसि। నీరాజనం దర్శయామి. నీరాజనానంతరం ఆచమనీయం సమర్పయామి. ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। మంత్రపుష్పం సమర్పయామి. ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ఆత్మప్రదక్షిణం సమర్పయామి. పునః పూజాం కరిష్యే. ఛత్రమాచ్ఛాదయామి. చామరాభ్యాం వీజయామి. నృత్యం దర్శయామి. గీతం శ్రావయామి. ఆందోళికామారోహయామి. సమస్త రాజోపచార దేవోపచార భక్త్యుపచార శక్త్యుపచార పూజా సమర్పయామి. యస్య స్మృత్యా చ నామోక్త్యా తపః పూజా క్రియాదిషు న్యూనం సంపూర్ణతాం యాతి సద్యో వందే తమీశ్వరం. మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వర యత్పూజితం మయా దేవా పరిపూర్ణం తదస్తు తే. అనేన లఘున్యాసపూర్వక రుద్రాభిషేచనేన భగవాన్ సర్వాత్మకः శ్రీ ఉమాబృహదీశ్వరः సుప్రీణాతు. ఏతత్ఫలం పరమేశ్వరార్పణమస్తు. క్షమా ప్రార్థనను పలుకుదాం. కరచరణకృతం వా करचरणकृतं वा కర్మవాక్కాయజం వా कर्म वा कायजं वा శ్రవణనయనజం వా श्रवणनयनजं वा మానసం వా పరాధం मानसं वा पराधं విహితమవిహితం వా विहितमविहितं वा సర్వమేతత్క్షమస్వ. सर्वमेतत्क्षमस्व। జయ జయ కరుణాబ్ధే. जय जय करुणाब्धे. శ్రీ మహాదేవ శంభో. श्रीमहादेव शम्भो. सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने अम्बिका प्राणनाथाय महादेवाय मङ्गलम्. श्रियः कान्ताय कल्याणनिधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। జయ.